Mallande, Varivar, Sodivaratharium, Shunarajim, Mallande, Kokumushenga, Apanyam, Mallande, Vidhaneshravane Jatam, Sitavana Viharinam, Avedasutam Devam, Hayagrim Ahammade, Vidhaneshravane Jatam, Sitavana Viharinam, Avedasutam Devam, Hayagrim Ahammade, Jnanandamyam Devam, Nirmalaspurikakriyam, Adaram Sarvityanam, Hayagrim Avasmahe, Lakshmi Hayagrim Piramal, Divya Tiruvadikale, Sharanam Sarva. Vedaaya Sarvanamatra क्रमक्षेत्रनिवासाय हेग्रीवाय मङ्गलम् मङ्गलं नरसिंहाय मङ्गलं मृदुन्दवे मङ्गलं निवासाय जलाद्रीशाय मङ्गलं लक्ष्मीधरलाक्षाङ्गदाख्या श्रीवत्सवक्षसे श्रीमङ्गलाय सर्वेषां श्रीरङ्गेशाय मङ्गलं श्रीकान्ताय कल्याणितेन्द्रेत्रिणां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् अस्तु श्रीधरस्तूर्यवासना वास्तुरसे श्रीहस्तिगिरिनाथाय देवराजाय मङ्गलं यादवादिनिवासाय सम्पत्पुत्राय मङ्गलम् नीराजनिवासाय नित्याय परमात्मने भद्राप्रणनाथाय श्रीजगन्नाथाय मङ्गलम् मङ्गलं गौतमेन्द्राय महनीय गुणात्मने सर्वभौमाय मङ्गलम् स्वाचिष्ठमालिका मन्दगन्धबन्धुर्विष्णवे श्रीकृतरोजाय योधाय नित्यमङ्गलम् श्रीनगर्या महापुर्यां दानवडेरणे श्रीन्द्रिणे मूलधाम्ने श्रीगोवाय मङ्गलम् केशववासञ्जनादवा श्रीवदर्वेर्सार्गै गर्गाय महाप्राज्ञे भाष्यकाराय मङ्गलम् मूलामूलावतीर्णाय तुष्टाकिलसूर्ये अमिजावाकुणे शेषां